ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीनुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीधस्य बीजाय चूडामणि कृतविधिर्वलयीकृतवास्पिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। पूर्वं व्याप्तिरुक्ता तद्ग्रहोपायस्तु न दर्शितः इत्यतस्तं दर्शयति। नाम व्याप्तिग्रहोपायः नाम कथं व्याप्तिः, व्याप्तिग्रहणे कः हेतुः इति इदानीम् अत्र किञ्चिदिव विचार्यते। व्यभिचारस्याग्रहोऽपि सहचारग्रहस्तथा हेतुर्व्याप्तिग्रहे हेतुर्व्याप्तिर्ग्रहे तर्कः क्वचित् शङ्कानिवर्तकः। नाम व्यभिचार व्यभिचारस्य अग्रहः अपि सहचारग्रहस्तथा हेतुः कुत्र व्याप्तिग्रहे व्याप्तिग्रहे व्यभिचारस्य अग्रहः सहचारस्य ग्रहः च हेतुर्भवति। नाम व्यभिचार विरह सहकृत सहचार ज्ञानम् इति इदमेव उच्यते। क्वचित् शङ्कानिवर्तकः तर्कः। तर्हि तर्कस्य क्व उपयोगः इत्युक्तौ क्वचित् व्याप्तिसंशय निवर्तकः भवति अथवा व्यभिचारसंशय निवर्तकः भवति इति उच्यते। व्यभिचार अग्रहः सहचारग्रहश्च व्याप्तिग्रहे कारणम्। व्यभिचार अग्रहस्य व्याप्तिग्रहे प्रतिबन्धकत्वात् तदभावः कारणम् इत्यर्थः। नाम प्रतिबन्धकाभावविधया व्यभिचार ज्ञानाभावस्य तत्र कारणत्वम् इति। एवम् अन्वयव्यतिरेकाभ्यां सहचारग्रहस्यापि हेतुता। अन्वयव्यतिरेकाभ्यां सहचारज्ञानमपि तत्र कारणं। साहचर्यज्ञानमपि तत्र अन्वयव्यतिरेकात् नाम यत्सत्त्वे कार्यसत्त्वे तत्र कारणसत्त्वं, कारणाभावे कार्याभावः इति तत्र अन्वयव्यतिरेक सहचारग्रहः इति उच्यते। भूयो दर्शनं तत्र पूर्वं तत्र भूयो दर्शनात् व्याप्तिग्रहः इति पूर्वम् उक्तं भवति तर्कसङ्ग्रहादिषु। तत्र इदं निराकृते यत् भूयो दर्शनं नियमेन अपेक्षते इति न। सकृद्दर्शनेनापि यदि व्यभिचारशङ्का न भवति तर्हि व्याप्तिर्गृह्यते इति उच्यते। भूयो दर्शनं तु न कारणं। व्यभिचार अस्फूर्तौ सकृद्दर्शनेऽपि क्वचिद् व्याप्तिग्रहात् नाम एकत्रैव अधिकरणे नाम एकस्मिन्नेव स्थले दृष्टं यत्र यत्र धूमस्तत्र अग्निः यत्र यत्र इति वीप्सा कदा भवति यदि अनेकत्र दृश्यते चेत्। किन्तु यत्र धूमस्तत्र अग्निः इति एकत्रैव दृष्टं। व्यभिचार अस्फूर्तिः इति इदम् अत्र मुख्यम्। अस्फूर्तिर्नाम किम्? अज्ञानाभावः। स्फूर्तिर्नाम ज्ञानं। व्यभिचारं न स्फूर्तं नाम न तटस्थं नाम तदा न आगतं मनसि। व्यभिचारग्रहः अथवा व्यभिचारः न स्मृतः अथवा व्यभिचारशङ्कापि न जातं तत्र। तदा तत्र व्यभिचारस्य अस्फूर्तौ यदि व्यभिचारज्ञानं नास्ति सकृद्दर्शनम् अस्ति नाम एकवारमेव तत्र हेतुसाध्ययोः दर्शनम् अस्ति तथापि तत्र व्याप्तिर्गृह्यते व्याप्तिग्रहात्। अतः व्याप्तिग्रहः तत्र सम्भवति इति। क्वचित् व्यभिचारशङ्का विधूननद्वारा भूयो दर्शनम् उपयुज्यते। तर्हि भूयो दर्शनं क्व उपयुज्यते नाम सर्वथा नापेक्षते वा इत्युक्तौ न। तस्य किञ्चित् प्रयोजनमस्ति। भूयो दर्शनं नाम बहुत्र स्थलेषु साध्यहेत्वोः दर्शनं। तर्हि तत् कुत्र उपयुज्यते इति चेत् व्यभिचारशङ्का विधूननद्वारा नाम व्यभिचारशङ्का निरसने तस्य कारणत्वमस्ति भूयो दर्शनं तत्र उपयुज्यते। यत्र तु भूयो दर्शनादपि शङ्का न अपैति यत्र तु भूयो दर्शनादपि शङ्का नापैति भूयो दर्शनम् अस्ति बहुत्र दृष्टं तथापि मनसि तत्र यदि शङ्का अस्ति व्यभिचारः नाम हेतुर्विना नाम हेतुं विनापि साध्यं क्वचित् सम्भवति इति यदि व्यभिचारशङ्का भवति तर्हि तत्र तु विपक्षबाधकः तर्कः अपेक्षितः। विपक्षबाधकतर्कः अपेक्षितः। तर्हि तत्र तर्कः नाम बहुत्र दृष्टम् इदं सर्वमस्ति अन्वयदृष्टान्तः अस्ति व्यतिरेकदृष्टान्तः अस्ति तथापि यदि क्वचिद् हेतुरस्तु साध्यं मास्तु अथवा न तदेव नाम साध्यां विनापि क्वचिद् हेतुः सम्भवति अतः हेतुरस्ति इत्यतः साध्यमस्ति इति न अनुमातुं शक्यते इति यदि शङ्का स्यात् तर्हि तादृशशङ्कायाः निरासार्थमेव तर्कः उपयुज्यते। तत्र तर्कः अपेक्षते व्यभिचारशङ्का निरासार्थम्
कथम् इति चेत् तथा हि वह्निविरहिण्यपि धूमः स्यादिति यद् आशंका वह्निविरहिण्यपि धूमः स्यादित्युक्तौ हेतुरस्तु साध्यं मास्तु वह्निर्मास्तु धूमः अस्तु इति यदि आशंका भवति तदा सा वह्निधूमयोः कार्यकारणभावस्य प्रतिसन्धानात् निवर्तते शंका सा नाम का सा शंकाया अस्ति सा वह्निधूमयोः कार्यकारणभावः वह्निः कस्य कारणं धूमस्य कारणं तर्हि वह्निधूमयोः कार्यकारणभावः एव तत्र हेतुरस्तु सा वह्निर्मास्तु धूमः अस्तु इत्याकारक शंकायाः निवर्तकं भवति यदि वह्निः किमर्थं कारणेन विना कार्यं क्वचित् न भवति अतः कारणेन विना धूमात्मककार्यं तत्र न संभवति इत्यतः यद्यत् तदेव उच्यते प्रतिसन्धानात् निवर्तते कथं यद्ययं वह्निमान् न स्यात् तदा धूमवान् न स्यात् अयं नाम यः पर्वतः यद्यै वह्निमान् न स्यात् तर्हि धूमवान् अपि न स्यात् कारणवान् न स्यात् तर्हि कार्यवान् अपि न स्यात् कारणं विना कार्यानुत्पत्तेः वह्निरूपकारणेन विना कार्यं न उत्पद्यते इत्यतः तत्र वह्निर्विना धूमस्य सत्ता न संभवति धूमस्तु दृश्यते अतः वह्निरप्यस्ति इत्यतः एवं रूपेण व्यभिचारशङ्कायाः निवर्तकम् व्यभिचारः नाम किं साध्याभावद्वृत्तित्वं तर्हि वह्निभावद्वृत्तित्वं तर्हि व्यभिचारशङ्का इत्यस्यापि अर्थः स एव भवति वह्निर्भवतु धूमः वह्निर्मास्तु धूमः अस्तु साध्यं मास्तु हेतुरस्तु इत्युक्तौ किमस्ति वह्न्यभाववति धूमस्य सत्ता तत्र आशङ्क्यते तादृश आशङ्कायाः निरासस्तावत् तत्र कार्यकारणभावेन भवति इति यदि च क्वचित् कारणं विना कार्यं भविष्यति तदा अहेतुकः एव भविष्यति इति तत्रापि आशंका भवेत् तदा सा व्याघातादपसारणीया तर्हि व्याघातात् सा शंका अपसारणीया नाम कारणेन विनापि कार्यं भवितुमर्हति इति यद्युच्यते अहेतुकः एव सः भवति नाम अकस्मादेव सः भवेत् कस्मात् नाम किं कारणात् अकस्मात् नाम कारणेन विना तर्हि कारणेन विनापि कार्यं किञ्चित् भवति इति उक्तम् इव भवति यदि कारणं मास्तु इति उच्यते किन्तु तत् मौलिकयुक्तिः अस्ति किमिति सर्वस्यापि कार्यस्य किञ्चित् कारणं स्यादिति इदं तत्र आधारभूता युक्तिः काचित् सर्वैरङ्गीक्रियते एव कारणेन विना न किञ्चित् कार्यं भवति अतः एव अस्माकं सम्प्रदायेषु कुत्रापि मिरकिल् इति किमपि न भवति मिरकिल् इति किमपि न मिरकिल् नाम किं कारणं किमपि न दृश्यते अतः कारणेन विनैव इदं कार्यम् उत्पन्नम् इदं कदाचिदपि अत्र अस्माकं सम्प्रदायेषु न अङ्गीक्रियते यदि हि कारणं विना कार्यं स्यात् तदा धूमार्थं वह्नेः तृप्त्यर्थं भोजनस्य वा नियमतः उपादानं तवैव न स्यात् तर्हि इदानीं पश्यन्तु कुत्रापि यदि कारणेन विनापि कार्यं क्वचित् स्यात् तर्हि धूमः कार्यं वह्निः तस्य कारणं धूमार्थी किं करोति वह्नौ प्रवर्तते वह्न्यर्थं प्रवर्तते यदि धूमः अपेक्षते इदानीम् अगरबत्ती अस्ति ततः धूमः आयाति सुगन्धः आयाति इति कृत्वा धूपः आयाति तर्हि धूमार्थं तत्र किं क्रियते इत्युक्तौ वह्न्यर्थं तत्र तस्य ज्वलनं क्रियते वा न वा अगरबत्ती इत्यस्य तर्हि यदि वह्निः तत्र धूमस्य कारणं न स्यात् तर्हि तत्र ज्वलने कुतो प्रवृत्तिः ज्वलनं विनापि तत्र धूमः यदि संभावयितुं शक्यते तर्हि ज्वलने एव नियमतः प्रवृत्तिः न स्यात् एवमेव तृप्त्यर्थं भोजनस्य भोजने किमर्थं भोजने भोजनार्थं न प्रवृत्तिः अस्माकं किन्तु तृप्त्यर्थं भोजनं क्रियते चेत् काचित् तृप्तिर्जायते अस्माकं तादृशतृप्त्यर्थं खलु अस्माभिर्गम्यते तत्र भोजनार्थम् अस्माभिः यत्नः क्रियते तर्हि तत्रापि यदि तृप्तिं प्रति भोजनं यदि कारणं न स्यात् तर्हि तृप्त्यर्थं नियमेन भोजने प्रवृत्तिः तत्र न स्यात् इत्यतः एतादृश भावस्य उत्थापनमेव तत्र तर्कः अस्य तर्कस्य किं प्रयोजनं व्यभिचारशङ्का निवर्तनमेव प्रयोजनम् एवं व्यभिचारशङ्का नियमेन भवति इति नास्ति अतः क्वचित् शङ्का निवर्तकः इति उक्तं क्वचित् इति यत्र व्यभिचारशङ्का तत्र तन्निरासार्थं तत्र तर्कः अपेक्षते यत्र स्वत एव शङ्का नावतरति नाम स्वभावतः एव शङ्कैव नावतरति सर्वत्र नियमेन शङ्का भवेदेव इति न नियमः तत्र तु न तर्कापेक्षा इत अतः तदिदमुक्तं तर्कः क्वचित् शङ्का निवर्तकः क्वचित् कदाचित् कादाचित् यदा शङ्का भवति तन्निवर्तकः तर्कः तत्र अपेक्षते इति
एतदुत्तरं पूर्वम् उपाधिविषये तथा नोक्तम् इत्यतः अत्र इदानीम् उपाधिविषये उच्यते। इदानीं परकीयव्याप्तिग्रहप्रतिबन्धार्थम् उपाधिं निरूपयति। इदानीं व्याप्तिग्रहोपायः उक्तः, इदानीं व्याप्तिप्रतिबन्धकं किञ्चित् अत्र निरूप्यते। एवं रूपेण अत्र अनयोः मध्ये प्रसङ्गः अस्ति। साध्यस्य व्यापको यस्तु हेतोरव्यापकस्तथा स उपाधिर्भवेत् तस्य निष्कर्षोऽयं प्रदर्श्यते। इदम् अस्माकं सुप्रसिद्धमेव। साध्यव्यापकत्वे सत् साधनाव्यापकत्वम् उपाधित्वं। तत्रापि पुनः दिनकर्यां चिन्मय स्मरसि वा कतिविध उपाधयः उक्ताः? चतुर्विध उपाधयः। एकं तु शुद्धसाध्यव्यापकत्वे सत् साधनाव्यापकत्वं, द्वितीयं किञ्चित् हेतुतावच्छेदकावच्छिन्न साध्यव्यापकत्वे सत् साधनाव्यापकत्वं, पक्षधर्मावच्छिन्न साध्यतावच्छेदकत्वे सत् साधनाव्यापकत्वं, उदासीनधर्मावच्छिन्न उदासीन। साध्यत्वे सत् साधनाव्यापकत्वं। तदेव अत्रापि उच्यते। सह श्यामः मित्रातनयत्वात् ननु साध्यत्व अभिमत व्यापकत्वे सत् साधनत्वाभिमत अव्यापकत्वम् उपाधिरित्यर्थः। इदं प्रसिद्धमेव। शुद्ध साध्यव्यापकत्वे सत् साधनाव्यापकत्वं। तर्हि एवमेव उच्यते चेत् तत्र दोषाः प्रतिपाद्यन्ते। ननु सः श्यामः मित्रातनयत्वात् इत्यत्र शाकपाकजत्वं जन्यत्वं न उपाधिः स्यात्। सः श्यामः मित्रातनयत्वात्, श्यामत्वमत्र साध्यं, मित्रातनयत्वम् अत्र हेतुः। मित्रा इति काचित् स्त्री, सा तस्य तनयत्वादेव अयं पुरुषः श्यामः इति तत्र श्यामत्वं तत्र साध्यते। किन्तु अत्र शाकपाकजन्यत्वं तत्र उपाधिः इति उच्यते। तत्र मित्रातनयत्वात् सः श्यामः इति न, किन्तु तत्र अन्यदेव तत्र कारणम् इति अभिप्रायः। अतः तत्र शाकपाकजन्यत्वम् उपाधिः। किन्तु केवल श्यामत्वं नाम श्यामरूपं, श्यामरूपव्यापकत्वं शाकपाकजन्यत्वे नास्ति। यतः श्यामरूपं यदस्ति तत् घटेप्यस्ति, तत्र शाकपाकजन्यत्वं नास्ति, तत्र कपालादिजन्यत्वमेव अस्ति इत्यतः तत्र साध्यव्यापकत्वं न स्यात्। अतः सश्यामो मित्रातनयत्वादित्यत्र शाकपाकजन्यत्वं न उपाधिः स्यात्। तस्य शाकपाकजन्यत्वस्य साध्यव्यापकत्वाभावात्। किमर्थं? श्यामत्वस्य घटादावपि सत्त्वात्। श्यामरूपं, श्यामत्वं नाम श्यामरूपं, श्यामरूपं तु घटादौ अप्यस्ति। एवमेव वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वात् इत्यत्र उद्भूतरूपवत्वन्नो। इदं प्रथमं स्थलं यदस्ति तत् नूतनं। द्वितीयं स्थलं तु पूर्वं तत्र दीपिकायाम् उक्तमेव अस्ति प्रायः। एवं वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वादित्यत्र उद्भूतरूपवत्वन्न उपाधिः। किमर्थं? प्रत्यक्षत्वस्य आत्मादिषु सत्त्वात् तत्र च रूपाभावात्। तत्र उद्भूतरूपवत्वं नाम साध्यव्यापकत्वं तत्र उपाधित्वेन अभिमते नास्ति। एवं ध्वंसो विनाशी जन्यत्वात् इत्यत्र भावत्वं न उपाधिः स्यात्। विनाशित्वस्य नाम ध्वंसो विनाशी, विनाशित्वं यदस्ति नाम ध्वंसप्रतियोगित्वं, विनाशित्वं किं विनाशित्वस्य प्रागभावेऽपि सत्त्वात् तत्र च भावत्वाभावात्। विनाशत्वं यदस्ति तत् प्रागभावेऽप्यस्ति, तत्र तु भावत्वं नास्ति इत्यतः साध्यव्यापकत्वं तत्रापि न स्यादिति चेन्न। यद्धर्मावच्छिन्न साध्यव्यापकत्वं तद्धर्मावच्छिन्न साधनाव्यापकत्वमित्यर्थे तात्पर्यात्। यद्धर्मशब्देन अत्र किं स्वीक्रियते? मित्रातनयत्वावच्छिन्न श्यामत्वस्य व्यापकं शाकपाकजत्वं। तर्हि अत्र हेतुतावच्छेदकावच्छिन्न साध्यव्यापकत्वं। मित्रातनयत्वं हेतुः तद्विशिष्टश्यामत्वं प्रकृते साध्यत्वेन नाम मित्रातनयत्वावच्छिन्न अत्र एवं रूपेण विभागः तत्र चतुर्विधः इत्येवं रूपेण नोक्तं, किन्तु तत्रोक्तः एव धर्मः अत्र अभिप्रेतः अस्ति। इति शाकपाकजन्यत्वं यदस्ति तत् मित्रातनयत्वावच्छिन्नश्यामत्वस्य अस्ति। नाम मित्रातनयत्व विशिष्टश्यामरूपं कुत्र मित्रातनये भवति, तत्र शाकपाकजन्यत्वम् अस्ति। नाम एवं तत्र अभिप्रायः कदाचित् गर्भावस्थायां यदि मात्रा केचन विशिष्टशाखाः यदि भुज्यन्ते तर्हि जायमानः पुत्रो वा पुत्री वा सा श्यामरूपा भवति, श्यामरूपविशिष्टः वा भवति इति अभिप्रायः आयुर्वेदादिषु प्रायः उक्तमस्ति। अतः मित्रातनयत्वादयं श्यामः इति न,
किन्तु मित्रातनयत्व अयं शाकपाकजन्यत्वं तत्र यदस्ति तत् मित्रायामेव अस्ति। किमर्थं मित्रा शाकपाकादि भोजनं कृतवती, अतः मित्रातनयत्वावच्छिन्नश्यामत्वं कुत्र मित्रातनये एव भवति, श्यामे मित्रातनये, तत्र शाकपाकजन्यत्वम् अस्ति इत्यतः साध्यव्यापकत्वं तत्र उपपद्यते। तदवच्छिन्न साधना व्यापकञ्च। एवमेव पक्षधर्म पक्षधर्मावच्छिन्न साध्यव्यापकत्वम् उच्यते। द्वितीयस्थले वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वादित्यत्र वायुः किमस्ति, बहिर्द्रव्यत्वम् अस्ति, नाम बहिरिन्द्रियजन्य प्रत्यक्ष विषयत्व विशिष्टद्रव्यत्वम् इत्यभिप्रायः। बहिर्द्रव्यत्वं बहिर्द्रव्यत्वावच्छिन्न साध्यव्या बहिर्द्रव्यत्वावच्छिन्न प्रत्यक्षत्वम् इदं कुत्र अस्ति, तत्र उद्भूतरूपवत्वम् इति नियमः अस्ति। बहिर्द्रव्यत्वावच्छिन्न प्रत्यक्षत्वं कुत्र, आत्मनि। बहिर्द्रव्यम् आत्मा, अंतर्द्रव्यं बहिर्द्रव्यं न। अतः बहिर्द्रव्यत्वावच्छिन्न प्रत्यक्षत्वस्य अधिकरणं भवति पृथिव्यादिकं, तत्र उद्भूतरूपवत्वम् अस्ति इत्यतः तत्र साध्यव्यापकत्वम् उपपद्यते। एवं बहिर्द्रव्यत्वावच्छिन्न साधनाव्यापकञ्च पुनः तत्र बहिर्द्रव्यधर्मत्वावच्छिन्नत्वे विशिष्ट प्रत्यक्षस्पर्शाश्रयत्वमिति स्वीकर्तव्यम्। तत्र तस्य अधिकरणं भवति किं वायुः, तत्र रूप उद्भूतरूपवत्वं नास्ति इत्यतः साधनाव्यापकत्वम् अपि तत्र उपपद्यते। एवमेव ध्वंसो विनाशी जन्यत्वादित्यत्र जन्यत्वावच्छिन्न साध्यव्यापकं भावत्वं। जन्यत्वात् तत्र जन्यत्वावच्छिन्न विनाशित्वम् इति स्वीक्रियते। तर्हि जन्यत्वावच्छिन्न विनाशित्व विशिष्टं तत्र प्रागभावो न भवति, किन्तु घटादि एव, ततः तत्र भावत्वमस्ति इत्यतः तत्र साध्यव्यापकत्वम् उपपद्यते इत्येवं रूपेण अत्र प्रसङ्गवशात् तत्र उपाधेः अपि प्रभेदाः ये सन्ति तेषामपि निरूपणम् अत्र कृतम्। सद्धेतौ तु एतादृशो धर्मः नास्ति, यदवच्छिन्नस्य साध्यस्य व्यापकं तदवच्छिन्नस्य साधनस्य च अव्यापकं किञ्चित्। नाम एवं रूपेण सद्धेतौ तु न भवति, साध्यव्यापकं साधन अव्यापकं किञ्चित् इत्येवं रूपेण तत्र न भवति। व्यभिचारिणि तु उपाध्यधिकरणं यत् साध्याधिकरणं यच्च उपाधिशून्यं साध्यव्यभिचाराधिकरणं तदन्यतरत्वावच्छिन्नस्य साध्यस्य व्यापकं साधनस्य च अव्यापकत्वम् उपाधेरन्ततः सम्भवति। तदेव व्यभिचारिस्थले तु एवं रूपेण सम्भवति इत्यतः अयं दोषः। अत एव लक्ष्यम् उपाधिस्वरूपम् एतदनुसारेण दर्शयति। सर्वे साध्य समानाधिकरणाः स्युरुपाधयः हेतोरेकाश्रये येषां स्वसाध्य व्यभिचारिता। तदेव उच्यते। सर्वेपि उपाधयः साध्य समानाधिकरणाः हेतोरेकाश्रये येषां स्वसाध्य व्यभिचारिता। साध्य व्यभिचारित्वं तावत् तत्र उपाधौ सम्भवति। स्वञ्च साध्यञ्च स्वसाध्ये तयोः स्वसाध्य तयोः व्यभिचारिता इति अस्ति। नाम हेतोः व्यभिचारी भवति, साध्यस्यापि व्यभिचारी तत्र हेतुर्भवति इत्यभिप्रायः। उपाधेः तर्हि कथं दूषकत्वम् इदं सर्वम् अधिकं मया कुतो न विव्रियते इत्युक्तौ पूर्वं तत्र दीपिकायाम् उक्तमस्ति इत्यतः। उपाधेः दूषकता बीजमाः व्यभिचारस्यानुमानम् उपाधेस्तु प्रयोजनम् इदं तत्रापि यो यद्व्यापक व्यभिचारी स तद्व्यभिचारी। नाम उपाधि व्यभिचारोन्नायकत्वेन उपाधेः तत्र हेत्वाभासत्वम् इति उच्यते, व्यभिचारोन्नायकत्वम् इति उच्यते। उपाधि यो यद्व्यापक व्यभिचारी स तद्व्यभिचारी इति नियमः उच्यते खलु। यः यद्व्यापक व्यभिचारी, यद्व्यापक नाम साध्यव्यापक उपाधि व्यभिचारी यः हेतुः सः तद्व्यभिचारी साध्यव्यभिचारी इत्येवं रूपेण साध्यव्यभिचारित्व अनुमानं तत्र उपाधिज्ञानस्य फलं भवति इति उच्यते। उपाधिव्यभिचारेण हेतौ साध्यव्यभिचारानुमानम् उपाधेः प्रयोजनमित्यर्थः। तथा हि यत्र शुद्धसाध्यव्यापकः उपाधिः तत्र शुद्धेनैव उपाधिव्यभिचारेण साध्यव्यभिचारम् व्यभिचारानुमानम्। यथा धूमवान् वह्नेरित्यादौ वह्निः धूमव्यभिचारी धूमव्यापक वह्निव्यापक आर्द्रेन्धन संयोग व्यभिचरितत्वात् तद् नाम तत्र वह्निः इति स्वीकर्तव्यं। तद्व्यापक नाम वह्निव्यापक न तदेवं खलु धूमव्यापक, क्षम्यतां, धूमव्यापक आर्द्रेन्धन संयोग व्यभिचरितत्वात् इति।
व्यापकव्यभिचारिणः व्याप्यव्यभिचार आवश्यकत्वात् तदेव यो यद्व्यापकव्यभिचारी स तद्व्यभिचारी यत्र तु किञ्चित् धर्मावच्छिन्नसाध्यव्यापकः उपाधिः तत्र तद्धर्मवति उपाधिव्यभिचारेण साध्यव्यभिचारमनुमानं यथा सः श्यामः मित्रातनयत्वादित्यादौ मित्रातनयत्वं श्यामत्वव्यभिचारी मित्रातनये शाकपाकजन्यत्वव्यभिचारात् तर्हि इदं स्पष्टमेव बाधानुन्नीत पक्षेतरस्तु साध्यव्यापकताग्राहक प्रमाणाभावात् स्वव्याघातकत्वाच्च नोपाधिः बाध अनुन्नीत पक्षेतरः नाम अग्रे उच्यते बाधोन्नीतस्तु उपाधिः भवत्येव यथा वह्निः अनुष्णः कृतकत्वादित्यादौ प्रत्यक्षेण वह्नावुष्णत्वग्रहे वह्नीतरत्वं तत्र उपाधिः यत्र तु उपाधेः साध्यव्यापकता सन्दिह्यते तत्र सन्दिग्धोपाधिः इदं भवतु अत्र अपेक्षते चेत् इदमहम् एकवारं दृष्ट्वा पुनः एकवारं वदामि उपाधेः दूषकता बीजम् इत्ययं पुनः शाकपाकम् इत्युक्ते किमुक्तम्? शाकपाकमित्यनेन विशिष्टशाकादिकं किञ्चित् भुज्यते चेत् तत्र तस्य पाकवशात् नाम गर्भे तस्य पाकवशात् जायमानशिशुः तत्र कृष्णवर्णेन भवति इति कश्चन नियमः नाम न गृहीतवन्। शाकं नाम ज्ञायते वेजिटेबल शाकविशेषस्य भोजनेन गर्भिण्यं शाकविशेषस्य भोजनेन जायमानशिशुः कृष्णवर्णीयः भवति इति अवगतम्? ज्ञातम्। अहम् अत्र किञ्चित् पुनः एकवारम् इदम् अत्र किञ्चित् विवरणम् अपेक्षते अतः इदं यतः अत्र बाधोन्नीतपक्षः बाधानुन्नीतपक्षः पक्षेतरः इत्यादिकमस्ति अतः तत् किञ्चित् अग्रिमपाठे भवतु अत्र पुनः पठामः इदम् उपाधेर्दूषकता बीजमित्यमुम् इति ग्रन्थम् अत्र अद्य एवमेव स्थापयामि।